रागस्वरूपपाषाढ्या ललिता त्रिपुरसुन्दर्याः स्वरूपं रागमस्ति। रागम् एव पाशं तस्याः हस्ते अस्ति। एतत् पाशेन अथवा रज्जुना अस्मान् तां प्रति सा आकर्षणं करोति। एतत् रागः असाधारण आसक्तिः। एतस्मात् विश्वस्य सृष्टिं सा करोति। एतत् पाशमेव अस्माकं विश्वस्य बन्धनं भवति। एतस्मात् समस्याः उद्भवन्ति। अतः पुनः वयं सर्वे तस्याः पादयोः क्षिपामः। एतत् रीत्या सा अस्मान् आकर्षणं करोति, मोक्षं ददाति। आढ्यः एतस्य अर्थः अधिकारः तस्याः वर्तते इति एतस्य अर्थः। एतस्य रागः पाशं रूपेण सा धारयति। पाशं पश् इति धातोः गच्छति। बन्धनम् एतस्य अर्थः। रज्जु अन्य शब्दः। विश्वस्य सृष्टिमेव तस्याः लीलया अथवा तस्याः रागेण उद्भूतम् अभिलाषेण उद्भवति। रागस्वरूपपाषाढ्या।